श्रीगणेशाय नमः। अथ श्री शैलपुत्री स्तोत्रम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिघानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हे भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननीं त्वं हे परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्रीं प्रणमाम्यहम्। चराचरेश्वरी त्वं हे महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओङ्कारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धि फलप्रदा। नमस्ते श्री शिवाय कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः त्रैलोक्यहृदयं शोभे देवे त्वं परमेश्वरे भक्तानुग्रहकारिणी कुलदेवे नमोऽस्तुते महादेवप्रियं करे बालानां हितकारिणी कुलवृद्धिकरे माता त्राहि मां शरणागतम् चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम् त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी कुलदेवी महाभागे कुलाद्रे कृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तुते सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जगदपापहरे देवे त्राहि मां शरणागताम् सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तुते विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम् बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि
मूढतां हर मे देवे त्राहि मां शरणागतम् वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिघानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हे भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननीं त्वं हे परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्रीं प्रणमाम्यहम् चराचरेश्वरी त्वं हे महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् ओङ्कारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धि फलप्रदा नमस्ते श्रीशिवाय कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः त्रैलोक्यहृदयं शोभे देवे त्वं परमेश्वरे भक्तानुग्रहकारिणी कुलदेवे नमोऽस्तु ते महादेवप्रियं करे बालानां हितकारिणी कुलवृद्धिकरे माता त्राहि मां शरणागतम् चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम् त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी कुलदेवी महाभागे कुलाद्रे कृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जगदपापहरे देवे त्राहि मां शरणागताम् सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम् बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि
मूढतां हर मे देवे त्राहि मां शरणागतम् वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिघानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हे भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननीं त्वं हे परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्रीं प्रणमाम्यहम् चराचरेश्वरी त्वं हे महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् ओङ्कारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धि फलप्रदा नमस्ते श्रीशिवाय कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः त्रैलोक्यहृदयं शोभे देवे त्वं परमेश्वरे भक्तानुग्रहकारिणी कुलदेवे नमोऽस्तु ते महादेवप्रियं करे बालानां हितकारिणी कुलवृद्धिकरे माता त्राहि मां शरणागतम् चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम् त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी कुलदेवी महाभागे कुलाद्रे कृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जगदपापहरे देवे त्राहि मां शरणागताम् सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम् बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि
मूढतां हर मे देवे त्राहि मां शरणागतम् वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिघानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हे भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननीं त्वं हे परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्रीं प्रणमाम्यहम् चराचरेश्वरी त्वं हे महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् ओङ्कारः मे शिरः पातु मूलाधारनिवासिनी हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धि फलप्रदा नमस्ते श्रीशिवाय कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः त्रैलोक्यहृदयं शोभे देवे त्वं परमेश्वरे भक्तानुग्रहकारिणी कुलदेवे नमोऽस्तु ते महादेवप्रियं करे बालानां हितकारिणी कुलवृद्धिकरे माता त्राहि मां शरणागतम् चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम् त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी कुलदेवी महाभागे कुलाद्रे कृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जगदपापहरे देवे त्राहि मां शरणागताम् सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम् बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि
मूढतां हर मे देवे त्राहि मां शरणागतम् वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिघानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हे भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननीं त्वं हे परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्रीं प्रणमाम्यहम् चराचरेश्वरी त्वं हे महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् ओङ्कारः मे शिरः पातु मूलाधारनिवासिनी हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धि फलप्रदा नमस्ते श्रीशिवाय कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः त्रैलोक्यहृदयं शोभे देवे त्वं परमेश्वरे भक्तानुग्रहकारिणी कुलदेवे नमोऽस्तु ते महादेवप्रियं करे बालानां हितकारिणी कुलवृद्धिकरे माता त्राहि मां शरणागतम् चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम् त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी कुलदेवी महाभागे कुलाद्रे कृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जगदपापहरे देवे त्राहि मां शरणागताम् सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम् बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि
मूढतां हर मे देवे त्राहि मां शरणागतम् वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिघानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हे भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननीं त्वं हे परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्रीं प्रणमाम्यहम् चराचरेश्वरी त्वं हे महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् ओङ्कारः मे शिरः पातु मूलाधारनिवासिनी हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धि फलप्रदा नमस्ते श्रीशिवाय कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः त्रैलोक्यहृदयं शोभे देवे त्वं परमेश्वरे भक्तानुग्रहकारिणी कुलदेवे नमोऽस्तु ते महादेवप्रियं करे बालानां हितकारिणी कुलवृद्धिकरे माता त्राहि मां शरणागतम् चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम् त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी कुलदेवी महाभागे कुलाद्रे कृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जगदपापहरे देवे त्राहि मां शरणागताम् सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम् बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि
मूढतां हर मे देवे त्राहि मां शरणागतम् वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिघानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हे भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननीं त्वं हे परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्रीं प्रणमाम्यहम् चराचरेश्वरी त्वं हे महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् ओङ्कारः मे शिरः पातु मूलाधारनिवासिनी हीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हुङ्कारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धि फलप्रदा नमस्ते श्रीशिवाय कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्ति समुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्यां महाघोरां त्राहि मां शरणागतः त्रैलोक्यहृदयं शोभे देवे त्वं परमेश्वरे भक्तानुग्रहकारिणी कुलदेवे नमोऽस्तु ते महादेवप्रियं करे बालानां हितकारिणी कुलवृद्धिकरे माता त्राहि मां शरणागतम् चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवाम् त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धि कुले जातः प्रसन्ना कुलेश्वरे कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी कुलदेवी महाभागे कुलाद्रे कृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जगदपापहरे देवे त्राहि मां शरणागताम् सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते विश्वे रूपे नमस्तुभ्यं त्राहि मां शरणागताम् बुद्धिं देहि यशो देहि जयं देहि द्विषो जहि
मूढतां हर मे देवे त्राहि मां शरणागतम्।